ॐ तत्सत् ॐ नमो भगवते वासुदेवाय तृतीयस्कन्धः अथ प्रथमोऽध्यायः श्रीशुक उवाच एवमेतत्पुरापृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत् यद्वा अयं मन्त्रक्रुद्धो भगवानखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं राजोवाच कुत्रक्षत्तुर्भगवता मैत्रेयेणा ससङ्गमः कदा वा सह संवाद एतद्वर्णय नः प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन्वरीयसी प्रश्नः साधुवादोपबृंहितः सूतुवाच स एव ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति श्रीशुक उवाच यदा तु राजा स्वसुता न साधून् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान्विबन्धून् प्रवेश्य लाक्षाभवने ददाह यदा सभायां कुरुदेवदेव्यः केशाभिमर्शं सुतकर्म गर्ह्यं न वारयामासनृपस्नुषायः स्वाश्रैर्हरन्त्यः कुचकुङ्कुमानि द्यूते त्वधर्मेण जितस्य साधो सत्यावलम्बस्य वनागतस्य न याच तोदास्समयेन दायम् तमो यद जात यदजातशत्रुः यदा च पार्थप्रहितः सभायां जगद्गुरुर्यानि जगादकृष्णः न तानि पुंसामृताय नानि राजो रुमेनेक्षतपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्तदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायं तितिक्षतो दुर्विषहं तवागः सहानुजो यत्र वृकोदराहिः दराहिः श्वसंनृशाय बिभेषि पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेषनृदेवदेवः स एष दोषः पुरुषद्विडास्ते गृहान् यमपत्यमत्या पुष्णासि कृष्णाद्विमुखो गतश्रीस्त्यजाश्वशैवं कुलकौशलाय इत्यूचिवंस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृत सत्स्पृहणीयशील क्षत्ता सकर्णाज सौ बलन क एन मत्रोपजुहव जिह्म दाया सुत यद बलिन पुष्ट तस्प आस्ते निर्वास्यताशुपुराश्वसान स मर्मसु पुरोमर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथो या दुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाह्वयात्तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्याम् स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जेष्वपङ्कतो येषु सरित्सरः अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनिष्वनन्यः गाम्पर्यटन्मेध्यविक्तवृत्तिः सदाप्लुतोधः वधूतः

वनौ यथा वेणुजवन् संश्रयम् संश्रयं संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां त्रितस्योशनसो मनोश्च पृथोरथाग्नेरसि तस्य वायोः तीर्थं सुदासस्य गवाङ्गुहस्य यच्छ्राद्धदेवस्य स आसिषेवे अन्यानि चेहद्विजदेवदेवैः कृतानि नानायतनानि विष्णुः प्रत्यङ्गमुख्याङ्कितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्वतिव्रज्य सुराष्ट्रमृद्धं सौवीरमत्स्यान्कुरु जाङ्गलांश्च कालेन तावद् तत्रोद्धवं भागवतं ददर्श सवासुदेवानुचरं वासुदेवानुचरं प्रशान्तं बृहस्पतिः प्राक्तनयं प्रतीतम् आलिङ्ग्यगाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानां कच्चित्पुराणौ पुरुषौ स्वनाभ्य पाद्मानुवृत्तेह किलावतीर्णौ आसात उर्व्याः कुशलं विधाय कृतक्षणौ कुशलं शूरगेः कच्चित्कुरूणां परमः सुहन्नो भामस्स आस्ते सुखमङ्गशौरिः यो वै श्वश्रूणां पितृवद्ददाति वरान्वदान्यो वरतर्पणेन कच्चिद्वरूथाधिपतिर्यदूनां प्रद्युम्न आस्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखं सात्वतवृष्णिभोजदाशार्हकाणामधिपः स आस्ते यमभ्यषिञ्चतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरेः सौम्यसुतः सदृक्ष आस्तेग्रणीरथिनां साधु साम्बः असूतयम् जांबवती व्रताढ़ देव गुहम योंबिकया धृतग्रे तो क्षेम स कच्चिदुयुधा न आस्ते यहागुनालब्धनूरहस्य लेभेज साधोक्षज सेवय गतिदीयां यतिर्दुरापा कच्चिद्बुधः स्वस्त्यनमिव आस्ते श्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसुश्वचेष्टतप्रेमविभिन्नधैर्यः कच्चिच्छिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधारदेवं त्रयी यथा अपि स्विदास्ते भगवान् सुखं वो यः सात्वतां कामदुघो निरुद्धः यमामनन्ति स्मः शब्दयोनिं मनोमयं सत्त्वरीयतत्त्वम् अपि स्विदन्ये च निजात्मदैवमनन्यवृत्या समनुव्रतायै हृदिकसत्यात्मज चारुदिष्णगदादयः स्वस्ति चरन्ति सौम्य अपि स्वदुर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपातिसेतुं दुर्योधनोतप्यतयत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृताघेष्वघमत्यमर्षि भीमो हि वद्दीर्घतमव्यमुञ्चत् यस्याङ्ग्रिपातौ रणभूर्णसेहे मार्गङ्गदायाश्चरतो विचित्रम् कच्चिद्यद् शोधारथयूथपानां गाण्डीवधन्वो परतारिरास्ते अलक्षितो यच्छरकूटगूढो माया किरातो गिरिशस्तुतोष यमावुतस्त्वित्तनयौ पृथायः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय परात्सुपर्णाविव वज्रिवक्त्रात् अहो पृथा ध्रियतेर्भका राज्येण विना कवीरोधिथो विजिगे धनुर्द्वय ककुभत सौम्याशोचे तमधपत भ्रात्रे परेताय विदुद्रुहेय निर्या तो ये नुत्स्वपू अहं स्वपुत्रान् समनुव्रतेन हरिर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्य पदवीं प्रसादाच्चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणान्त्रिमदोत्पथानां महीं मुहुश्चालयतां च मूभिः वधात् प्रपन्नार्तिजिहीर्षयेशोऽप्युपैक्षताघं भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यथा कोर्हति देहयोगं परोगुणानामुत कर्मतन्त्रं तस्य प्रपन्नाखिललोकपानामवस्थितानामनुशासने स्वे यदुष्वजस्य जातुजस्ता सखे की तीर्थकीर्तेमद्भागवते महापुराणे पारमहिया संहितायां तृतीय स्कंधे विदुरोधव संवाद प्रथमोऽध्यायः श्रीकृष्णार्पणमस्तु